वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति नागेशोपाध्याय प्रणीत वैयाकरण सिद्धान्त लघुमञ्जूषां समाश्रित्य सुबर्थ विचारे यत् पंचदशं पत्रं वर्तते तत्र अधिकरणे अतिव्याप्ति वारणम् उपकार विचारः इत्यंशम् आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, तण्डुलं पचति इत्यादौ कर्मणः अधिकरणता वारणं, मोक्षे इच्छति इति प्रयोगवारणम्, अधिकरणस्य उपकाराः, पाठस्य सारः इत्येते मुख्याः अंशाः सन्ति। आदौ अस्य पाठस्य आरम्भात् प्राक् प्रस्तावनारूपेण अतीतपाठसम्बद्धतया किञ्चिदिव प्रस्तूयते। अतीते पाठे सप्तम्यधिकरणे च इति सूत्रस्य लघुव्याख्यानं कृतं। भर्तृहरिदिशा अधिकरणलक्षणं, शास्त्रे क्रियाविषयकमेव अधिकरणम् इति प्रतिपादनं, साक्षात् क्रियाश्रये कर्तृकर्मणि भवतः परम्परया क्रियाश्रयत्वे तु अधिकरणता इति प्रतिपादनं, कालः न अधिकरणं भवति, सर्वदा कालः कर्ता एव भवति इति निरूपणं। ततः परम्परया कारकत्वमपि तमग्रहणेन ज्ञाप्यते इति। भर्तृहरिकारिकायां व्यवहिताम् इत्येव सिद्धे असाक्षात् इत्यस्य प्रयोजननिरूपणम्। एवमाद्याः अंशाः अतीते पाठे विचारिताः। सम्प्रति एतत् पाठसम्बद्धतया उपोद्घातरूपेण किञ्चिदेव प्रस्तूयते। अस्मिन् पाठे तण्डुलं पचति इत्यादौ तण्डुलादीनाम् अधिकरणत्ववारणं, मोक्षे इच्छति इति प्रयोगवारणं, वाक्यपदीयरीत्या त्रिविध अधिकरणता, औपश्लेषिकादिषु त्रिष्वपि अधिकरणेषु उपश्लेषः नाम सम्बन्धः समानः इति प्रतिपादनम्। उदाहरणेषु तत् अधिकरण समन्वयः, उपकाराणां भेदः, गुरौ वसति खे शकुनयः इत्यादौ अधिकरणत्व समन्वयः, एवमाद्याः अंशाः अस्मिन् पाठे प्रस्तोष्यन्ते। अत्र नागेशोपाध्यायस्य ग्रन्थः एवमस्ति। कर्मणः अधिकरणत्वं प्राप्तं किंतु वारयितुं शक्यम् इति। कथम् इत्युक्ते यद्यपि तण्डुलं पचति इत्यादौ धात्वर्थफलरूपकर्मद्वारा क्रियाश्रयत्वं तण्डुलादेरस्ति, तथापि व्यापारजन्यफलाश्रयत्वस्य सत्वेन परया कर्मसंज्ञया बाधात् न दोषः। फलस्य स्वभिन्नक्रियाश्रयत्वाभावेन तण्डुलस्य सुतरां तदाश्रयत्वाभावाच्च इति ग्रन्थः अस्ति मञ्जूषाकाराणां। तत्र एवम् अर्थः विवर्यते। चैत्रस्तण्डुलं पचति इति वाक्यं वर्तते। अत्र कर्ता चैत्रः, तन्निष्ठः यः व्यापारः इत्युक्ते विक्लित्यनुकूलः पूत्कारादिर्व्यापारः, तज्जन्यं यत्फलं विक्लित्तिः, तादृशविक्लित्तिरूपफलस्य आश्रयत्वेन तण्डुलस्य कर्मसंज्ञा भवति। तेन कर्मणि द्वितीया इति सूत्रेण तण्डुलशब्दोत्तरं द्वितीया विभक्तौ तण्डुलम् इति सिद्ध्यति। अनया रीत्या चैत्रः तण्डुलं पचति इत्यत्र कर्मसंज्ञा तन्निमित्तिका द्वितीया विभक्तिश्च साधिता। एवं स्थिते
केषुचित् प्रयोगेषु फलाश्रयः न श्रूयते। नाम कर्मसंज्ञा कस्य उक्ता कर्तुरीप्सितमं कर्म इति सूत्रेण इत्युक्ते व्यापारजन्य फलाश्रयस्य, किन्तु क्वचित् आश्रयः तत्र न लभ्यते, तदानीं फलमेव व्यपदेशवद्भावेन फलाश्रयत्वेन विवक्ष्यते। यथा स्तोकं पचति इति वाक्यं वर्तते। कर्ता पूर्वदेव, कर्ता चैत्रः, तन्निष्ठः यः व्यापारः इत्युक्ते विक्लित्यनुकूलः फूत्कारादिर्व्यापारः, तज्जन्यं यत्फलं विक्लित्तिः, तदाश्रयः इत्युक्ते कोऽपि नास्ति। तज्जन्यं यत्फलम् इत्युक्ते स्तोकरूपं फलं वर्तते, फलाश्रयस्तु नास्ति। अतः अत्र व्यपदेशवदेकस्मिन् इति नियममाश्रित्य, नाम फलेपि फलाश्रयत्वं तत्र आरोप्यते। यथा कस्यचन पुरुषस्य एकस्यैव पुत्रस्य सत्त्वे अयमेव मम ज्येष्ठः पुत्रः, अयमेव मध्यमः पुत्रः, अयमेव मम कनीयान् पुत्रः इति व्यवहारः यथा वर्तते एकस्मिन्नपि, तद्रीत्या स्तोकं पचति इत्यादौ फलमपि स्तोकमित्येव, एवं फलाश्रयोऽपि स्तोकमित्येव इत्येवं समाश्रित्य फलस्यापि व्यपदेशवद्भावेन फलाश्रयत्वात् कर्मसंज्ञा तन्निमित्तिका द्वितीया च सिद्ध्यति इति द्वितीया भक्त्यर्थविचारावसरे इदं सर्वं विचारितम्। तद्रीतेः आश्रयणे तण्डुलस्य अधिकरणता प्राप्नोति, यथा तत्र स्तोकस्य कर्मसंज्ञा एवं तण्डुलं पचति इत्यत्र तण्डुलस्य अधिकरणता प्राप्नोति। कथम् इति चेत् अत्रापि पूर्वदेव, कर्ता चैत्रः, तन्निष्ठः यः व्यापारः इत्युक्ते विक्लित्यनुकूलः फूत्कारादिर्व्यापारः, तज्जन्यं यत्फलम् इत्युक्ते विक्लित्तिः, इतारभ्य जागृत्या द्रष्टव्यं। व्यपदेशवद्भावेन विक्लित्यरूपं फलमपि फलाश्रयत्वेन स्वीक्रियते अस्माभिः। तत्र भवद्भिः यथा स्तोकं पचति इत्यादौ व्यपदेशवद्भावेन फलस्य स्तोकस्यापि फलाश्रयत्वम् इत्युक्तं व्यपदेशवद्भावेन, तद्वत् प्रकृतेऽपि व्यपदेशवद्भावेन विक्लित्यरूपफलस्यापि फलाश्रयत्वं स्वीक्रियते। तथा च तस्याः विक्लित्तेः कर्मसंज्ञा, तद्वारा कर्तृकर्मद्वारा क्रियायाः आश्रयः कर्मसंज्ञा स्यात् इत्युक्तत्वात् अत्र जागृते श्रूयतां विक्लित्यरूपकर्मद्वारा, सिद्धान्ते तु तण्डुलरूपकर्मद्वारा क्रियाश्रयत्वात् स्थाल्यादीनाम् अधिकरणसंज्ञा इत्युच्यते। सम्प्रति व्यपदेशवद्भावस्य समाश्रयणे विक्लित्यरेव कर्म इति हेतोः तादृश विक्लित्यरूपकर्मद्वारा तदाश्रयत्वात् तण्डुलः पाकक्रियाश्रयः इति हेतोः आधारोधिकरणसूत्रेण अधिकरणत्वात् तण्डुलशब्दात् अधिकरणे सप्तमी विभक्तिः स्यात् इति महान् अयम् आक्षेपः। अत्र समाधानम् उच्यते, फूत्कारादिव्यापारजन्यफलाश्रयत्वेन तण्डुलः कर्मापि भवति। भवदुक्तं सत्यं व्यपदेशवद्भावेन फलस्य विक्लित्तेरपि फलाश्रयत्वात् कर्मद्वारा, नाम विक्लित्यरूपकर्मद्वारा तत्र तण्डुलस्य अधिकरणसंज्ञा प्राप्नोति इति भवदुक्तं सत्यं। किन्तु तस्यैव तण्डुलस्य फूत्कारादिव्यापारजन्यफलाश्रयत्वेन कर्मसंज्ञापि प्राप्नोति। अत्र व्यपदेशवद्भावेन विक्लित्यरूपकर्मद्वारा अधिकरणता च प्राप्नोति। नाम एकस्यैव तण्डुलस्य भवदुक्तरीत्या अधिकरणता प्राप्ता, एवं फूत्कारादिव्यापारजन्यफलाश्रयत्वेन कर्मतापि प्राप्ता, तदानीं विप्रतिषेधे परं कार्यम् इति
नियमम् आश्रित्य परत्वात् अत्र कर्म संज्ञैव भवति तेन कर्म निमित्तगा द्वितीयैव भवति यदा कर्म संज्ञा तदानीम् अधिकरण संज्ञायाः भावेन न सप्तमी इत्येवं रीत्या समाधानं वक्तुं शक्यते। एवं स्थिते काष्ठैः स्थाल्यां तण्डुलं पचति एवं आसने उपविशति इत्येवमादिषु अधिकरण संज्ञायाः विचारः कृतः तिलेषु तैलमित्यादौ। सम्प्रति मोक्षे इच्छति इति प्रयोगः प्राप्नोति इति पुनः आक्षेपः। न च मोक्षे इच्छा अस्ति इतिवत् मोक्षे इच्छति भवति इत्यस्य आपत्तिः नाम इति वाच्यम् इति अध्याहारः कर्तव्यः। समाधानमुच्यते अन्तरङ्गत्वेन परत्वेन च कर्मत्वस्यैव प्रवृत्तेः मोक्षे इच्छा इत्यादौ प्रत्ययोपात्त इच्छा द्वारा अस्तिक्रियायाम् अन्वयस्य विवक्षितत्वेन अधिकरणत्वं प्रकृत्यर्थ साध्य इच्छा द्वारा तत्र अन्वयेतु कर्मत्वं षष्ठ्येव बोध्या इति। नाम मोक्षे इच्छति इति प्रयोगः शङ्कितः तस्याः शङ्कायाः निवारणम् अत्र कृतं। नागेशोपाध्यायानाम् अयम् आशयः तत्र का तर्हि इयं वाचो युक्तिः भवति पचति पक्ष्यति भवति अपाक्षीत् भवति इति भूवादयो धातवः इति सूत्रे भाष्ये प्रश्नः कृतः। पुनः प्रश्नः श्रूयताम्। का तर्हि इयं वाचो युक्तिः भवति पचति भवति पक्ष्यति भवति अपाक्षीत् इति। नाम किं संबंधमूलिका इयं वाचो युक्तिः। वाचो युक्तिः नाम वाक्यप्रयोगः। विलक्षणोऽयं प्रयोगः भगवतः भाष्यकारस्य। वाचो युक्तिः इति शब्दस्य अर्थः भवति वाक्यप्रयोगः। नाम लोके क्वचित् भवति पचति भवति पक्ष्यति भवति अपाक्षीत् कथमत्र सामानादि भवति पचति इत्यत्र शङ्का नास्ति, किन्तु भवति पक्ष्यति भवति इति वर्तमानकाले पक्ष्यति इति भाविनि एवं भवति अपाक्षीत् भवति वर्तमानकाले अपाक्षीत् इति भूते किं सम्बन्धमूलिका इयं वाचो युक्तिः अनयोर्द्वयोः कालः कथं घटते इति चेत् समाधानमुक्तम्। एषैषा वाचो युक्तिः पचादयः भवति क्रियायाः कर्त्र्यः भवन्ति इति। भवति पचति भवति गच्छति भवति लिखति एवमेव भवति लेखिष्यति भवति पठिष्यति इत्यादौ सर्वत्रापि पचादयः ये ये विशेषधातवः सन्ति ते सर्वेपि भवति क्रियायाः नाम धातवः इत्युक्ते धातुपातक्रिया कर्त्र्यः भवन्ति इति। साध्यसाधनभावः सम्बन्धः न तु सामान्यविशेषभावः इत्यत्र कैयटः। नाम पक्ष्यति भवति अपाक्षीत् भवति इत्यत्र उभयोः सम्बन्धः कः इत्युक्ते साध्यसाधनभावरूपः सम्बन्धः भवति न तु सामान्यविशेषभावाख्यसम्बन्धः। साध्यसाधनभावः सम्बन्धः नाम क्रियाकारकभाव एव इति द्योतः। एतावता भवति पचति भवति पक्ष्यति भवत्यपाक्षीत् इत्यादौ उभयोः क्रिययोः कः सम्बन्धः इत्युक्ते साध्यसाधनभावः इत्युक्तम्। साध्यसाधनभावः नाम क्रियाकारकभावसम्बन्धः इति उद्योतकाराः अभिप्रयन्ति। तदवलम्ब्य मोक्षे इच्छा अस्ति इतिवत् मोक्षे इच्छति भवति इति कुतो न इति। तदवलम्बे इत्युक्ते भाष्यकाराणां प्रयोगाः पूर्वं प्रदर्शिताः। भवति पचति
भवति पक्ष्यति भवति अपाक्षीत् तद्रीत्या अत्रापि मोक्षे इच्छति भवति इति प्रयोगः कुतो न भवति। मोक्षे इच्छा अस्ति इति प्रयोगे सत्तायाम् इच्छा कर्त्री तद्वारा क्रियाश्रयत्वात् मोक्षस्य अधिकरणत्वेन सप्तमी प्रवृत्ता। कुत्र? मोक्षे इच्छा अस्ति, तत्र भवद्भिः मोक्षस्य अधिकरणत्वम् अंगीकृतम्। अतः मोक्षे इच्छा अस्ति इति प्रयोगे अस्ति नाम सत्तायाम् इच्छा कर्त्री भवति, तद्वारा क्रियाश्रयत्वात् मोक्षस्य अधिकरणत्वेन सप्तमी विभक्तिः प्रवृत्ता। तत्र नास्ति शङ्का। तद्वत् मोक्षे इच्छति भवति इत्यत्रापि कुतः अधिकरणत्वं न भवति इति। यतोहि इच्छतीति तिङन्तोपातक्रियायाः भवने कर्तृत्वं नाम अत्रापि एवमेव इच्छति इति कर्त्री भवति। पूर्वं यथा इच्छा कर्त्री भवति इत्युक्तम् अत्र इच्छति इति कर्त्री भवति। तद्वारा मोक्षस्य क्रियाश्रयत्वात् अधिकरणत्वं स्यादेव। यदा अधिकरणत्वं तर्हि मोक्षे इच्छति भवति इत्येवं रीत्या प्रयोगः स्यात् इत्याक्षेपः कृतः। तत्र उच्यते सत्यं भोः, नाम मोक्षम् इच्छति इति वस्तुतः कर्मत्वं। भवदुक्तरीत्या मोक्षे इच्छा अस्ति इत्यत्र यथा मोक्षस्य अधिकरणसंज्ञा सप्तमी विभक्तिश्च एवं मोक्षे इच्छति भवति इत्यत्रापि मोक्षस्य अधिकरणत्वं भवतु इति तव प्रश्नः। सत्यं, किन्तु अत्र पूर्वम् उक्तया रीत्या मोक्षस्य भौदुक्तरीत्या अधिकरणता प्राप्नोति। एवं कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञापि प्राप्नोति। तत्र परत्वात् अन्तरङ्गत्वात् च कर्मसंज्ञैव प्रवर्तते। तेन द्वितीया विभक्तिरेव भवति। मोक्षम् इच्छति इत्येव भवति, मोक्षे इच्छति इति न भवति इति समाधानम्। इषु इच्छायाम् इति धातुः इच्छानुकूल मनस्संयोग व्यापारवाचकः अयं धातुः। इच्छारूप फलाश्रयत्वेन इच्छानुकूल मनस्संयोग व्यापारवाचकः इत्युक्ते इष धातोः फलं किम् इत्युक्ते इच्छा। तदनुकूलः व्यापारः कः इत्युक्ते मनस्संयोगरूपो व्यापारः, आत्मनस्संयोगरूपो व्यापारः। अतः इच्छारूप फलाश्रयत्वेन मोक्षस्य कर्मत्वं प्राप्तम्। पूर्वोपस्थित इच्छारूप फलाश्रयत्वेन अंतरंगत्वात् कर्मत्वमेव। भवता यद्यपि उक्तं, किन्तु अंतरंगत्वात् कथम् अंतरंगत्वम् इत्युक्ते पूर्वोपस्थित इच्छारूप फलाश्रयत्वेन कर्म अंतरंगं भवति इति हेतु अंतरंगत्वात् कर्म। अनन्तरं विप्रतिषेधे परङ्कारसूत्रानुसारम् अधिकरण संज्ञापेक्षया कर्म संज्ञा परा भवति इति हेतोः परत्वाच्च मोक्षस्य कर्म संज्ञा एव भवति न त्वधिकरण संज्ञा। पुनः प्रश्नः, मोक्षे इच्छा इति कृदन्त प्रयोगे कर्मणि षष्ठी कुतो न? भवता एव उक्तं मोक्षे इच्छति इति प्रयोगः नैव भवति, अधिकरण संज्ञां बाधित्व कर्म संज्ञा भवति। तेन द्वितीयेव अवश्यम् अंगीक्रियते, मोक्षम् इच्छति इत्येव भवति। तर्हि यथा जगतः कर्ता कृष्णः इत्यत्र जगतः नाम कर्म संज्ञा तन्निमित्तिका या द्वितीया विभक्तिः प्राप्ता तां बाधित्वा कर्तृकर्मणोः कृति कृदन्तेन योगे जगतः कर्मणः तत्र द्वितीयां बाधित्वा षष्ठी विभक्तिर्भवति इत्युक्तं। तद्रीत्या अत्रापि इच्छा इति पदं कृदन्तं। तेन योगे मोक्षस्य इच्छा इति प्रयोगः कर्मणि षष्ठी कुतो न भवति
इति प्रश्नः। समाधानं भोः प्रत्ययोपात्त इच्छा द्वारा अस्तिक्रियायाम् अन्वयस्य विवक्षया अधिकरणता। तव प्रश्नः अत्यन्तं समीचीनः। अत्र आदौ इच्छा इति शब्दः कथं निष्पन्नः इति किञ्चित् विचारयामः। इषु इच्छायाम् इत्यस्मात् धातोः इच्छा इति सूत्रेण निपातनात् श इति प्रत्ययः, तस्मादेव निपातनात् सार्वधातुक इति सूत्रेण प्राप्तः यः यक् तदभावश्च। इदानीं श इति प्रत्ययः कस्मिन् अर्थे इत्युक्ते भावे अयं प्रत्ययः। नाम इषु धातुः क्रियावाचकः, एवं अत्र इच्छा इत्यत्र श्रूयमाणः श इति प्रत्ययोऽपि क्रियावाचकः। एतावत् अत्र द्वे क्रिये स्तः इच्छा इत्यत्र धातुना एका क्रिया अभिधीयते, तदुत्तरवर्तिना श इति प्रत्ययेन एका क्रिया अभिधीयते। किञ्चित् तत्र भेदः अस्ति। सिद्धावस्थापन्नः धात्वर्थः भावः श इति प्रत्ययेन उच्यते, साध्यावस्थापन्नः धात्वर्थः धातुना उच्यते। अतः इदानीं भवदुक्तरीत्या प्रत्ययोपात्त इच्छा द्वारा श इति प्रत्ययेन उपात्ता या इच्छा तद्वारा अस्तिक्रियायाम् अन्वयस्य विवक्षा क्रियते चेत् अधिकरणता। यदि तु धातोपात्त साध्यरूप इच्छा द्वारा अन्वयः तौ विवक्षितः, तदानीं मोक्षस्य न अधिकरणत्वं कर्मत्वमेव, तेन कर्मणि षष्ठी विभक्तिर्भवति, मोक्षस्य इच्छा इत्यपि भवति। अतः मोक्षे इच्छा इत्येव भवति, मोक्षस्य इच्छा इति प्रयोगः न भवति इति नास्माकम् आशयः। प्रयोगद्वयस्यापि साधुत्वम् अस्त्येव, किन्तु अयं पन्थाः अत्र सुष्ठु विलोकनीयः। यत्र श प्रत्ययोपात इच्छा द्वारा अस्तिक्रियायाम् अन्वयः भवति तदानीम् अधिकरणता, तेन मोक्ष इच्छा इति। यत्र तु इषु धातूपात्त साध्यरूप इच्छा द्वारा अन्वयः भवति तदानीं मोक्षस्य अधिकरणत्वं नास्ति, कर्मत्वमेव, तेन भवदुक्तरीत्या षष्ठी विभक्तिः भवत्येव। तदुक्तं नागेशोपाध्यायेन प्रकृत्यर्थ साध्य इच्छा द्वारा तत्र अन्वयेतु कर्मत्वात् षष्ठ्येव बोध्या। एतावन्तम् आशयं मनसि निधाय श्रीमता नागेशोपाध्यायेन प्रोक्तं प्रकृत्यर्थ, प्रकृतिर्नाम धातुः, धात्वर्थ साध्येच्छा द्वारा तत्र अन्वयेतु कर्मत्वात् षष्ठ्येव बोध्या इति नागेशोपाध्यायस्य पंक्तिः। अयमत्र सारः। नाम मोक्षे इच्छा इति कदा भवति, मोक्षस्य इच्छा इति कदा भवति इति पूर्वमुक्तमेव, इतोपि किञ्चित् स्फुटप्रतीत्यर्थम् उच्यते। भावे इत्यादिभिः सूत्रैः विहितैः घयादिभिः पाकः इत्यादौ सिद्धावस्थापन्ना क्रिया उच्यते। धातुना तु साध्यावस्थापन्ना क्रिया विधीयते इत्यंशः वस्तुतः वैयाकरणभूषणसारे महता विस्तरेण अयं विचारः प्रतिपादितः अस्ति। घयाद्यन्तस्थले प्रत्ययेन सिद्धावस्थापन्ना क्रिया विधीयते, धातुना साध्यावस्थापन्ना क्रिया विधीयते इति भवतु। इच्छा इति पूर्वमुक्तं श प्रत्ययान्तोऽयं शब्दः। श प्रत्ययः इत्युक्ते कश्चन कृत् प्रत्ययः। एतावत् इच्छा इति कृदन्तः भवति। कृदर्थद्वारा अन्वयविवक्षाया, नाम कृत्प्रत्ययः श, तदर्थः भावः, तद्वारा अन्वयविवक्षाया मोक्षस्य अधिकरणता, मोक्षे इच्छा अस्ति। धात्वर्थसम्बन्धाभावात् कर्मत्वम् अत्र न भवति। धातोपात्त साध्यक्रिया द्वारा अन्वयेतु कर्मत्वात् षष्ठी मोक्षस्य इच्छा इति भवति। एतावता
केचन आक्षेपाः अधिकरणसंज्ञायाम् अधिव्याप्तिप्रदर्शनं तेषाम् आक्षेपाणां निराकरणं च जातं। सम्प्रति अधिकरणक्रियोपकारकाः इति केचन सन्ति। क्रियोपकारकाः इति तच्च भर्तृहरिणा एव उक्तं। भर्तृहरिणा वस्तुतः अधिकरणं यथा पूर्वं त्रेधा विभक्तं वैषयिकम् अभिव्यापकम् एवं तत्र औपश्लेषकं चेति। तत्र भर्तृहरेः कारिका एवमस्ति उपश्लेषस्य च भेदस्तिलाकाशकटादिषु उपकारास्तु भिद्यन्ते संयोगि समवायिनाम् अविनाशो गुरुत्वस्य प्रतिबन्धे स्वतन्त्रता दिग्विशेषादवच्छेदः इत्याद्या भेदहेतवः। नाम अत्र कारिकाद्वयेन अधिकरणस्य त्रैविध्यम् उक्तम्। अस्मिन्नेव समये केचन उपकाराः इति भवन्ति अधिकरणसंज्ञायाः, तदपि अत्र प्रोक्तम्। उपश्लेषस्य चाभेदस्तिल आकाशकटादिषु एकैकं पश्यन्तु। तिल इति कथनेन तत्र अभिव्यापकम्, आकाश इति कथनेन वैषयिकम् अधिकरणं, कट इति कथनेन औपश्लेषकम्। उपश्लेषस्य उपश्लेषशब्दः अत्र सम्बन्धपरः। अग्रे आयाति, पूर्वमपि आगतं। त्रिष्वपि अधिकरणेषु उपश्लेषः नाम सम्बन्धः समानतया वर्तते। तत्र त्रिषु केचन विशेषाश्च सन्ति। उपकारास्तु भिद्यन्ते संयोगि समवायिनाम् अविनाशो गुरुत्वस्य प्रतिबन्धे स्वतन्त्रता दिग्विशेषादवच्छेदः इत्याद्य भेदहेतवः। विवरणं पश्यामः। तिलाकाशकटादिषु नाम तिलेषु आकाशे कटे च उपश्लेषस्य नाम सम्बन्धस्य अभेदश्च इत्युक्ते अभेद एव। कथम् इत्युक्ते तिलेषु तैलम् इत्युक्ते अभेदः। एवं खे शकुनयः, आकाशे शकुनयः, एवं कटे शेते, अत्र अभेदः एव इति। कथम् इत्युक्ते संयोगि समवायिनाम् इत्युक्ते आधेयेन संयोग आधाराणां समवायवताम् आधाराणां संयोगि समवायिनाम् इत्युक्ते आधेयेन संयोगी यः भवति समवायी च यः भवति तादृशानाम् आधाराणाम् उपकारास्तु क्रियोपकारकास्तु भिद्यन्ते भिन्नाः भवन्ति। अविनाशः आधारस्य विनाशाभावः गुरुत्वस्य नाम भारस्य इति स्थूलतः प्रकृते वक्तुं शक्यते। प्रतिबन्धे निरोधे स्वतन्त्रता कर्तृत्वं तथा दिग्विशेषादवच्छेदः नाम कस्याश्चित् दिशः सम्बन्ध निरासः इत्याद्याः इत्युक्ते एवमादयः भेदहेतवः क्रियोपकारक भेदे कारणभूताः भवन्ति। अत्र नागेशोपाध्यायः वदन्ति औपश्लेषक अभिव्यापक वैषयिकेषु त्रिष्वपि उपश्लेषः अस्ति वा। उपश्लेषः नाम सम्बन्धः, तद्भेदात् तु त्रित्वेन व्यवहारः। कटे आस्ते इत्यादौ संयोगिन्याधारे कतिपय अवयव व्याप्ते इव सम्बन्धः। तिलेषु तैलम् इत्यादौ समवायिनी समस्तावयव व्याप्त्या सम्बन्धः। खे शकुनयः इत्यत्र आकाशस्य तात्विकावयवाभावात् कल्पितदेशत्वात् वैषयिकत्वं। कल्पितदेशापेक्षया च अत्रापि उक्त्या अन्यतरः उपश्लेषः इति। कर्तृकर्मद्वारा क्रियाश्चर्यत्वम् अधिकरणत्वम् इति लक्षणं त्रिष्वपि अनुगतम्। औपश्लेषिकं नाम श्लेषस्य अर्थात् मुख्यस्य सर्वाधारव्याप्तिरूपस्य मुख्यस्य सम्बन्धस्य समीपं यद्वर्तते तत्कृतम् औपश्लेषिकम्। यथा कटे आस्ते संयोगिनि आधारे कटे
कतिपय अवयवव्याप्त्या एव चैत्रस्य सम्बन्धः अस्ति। नाम घटस्य यावन्तः अवयवाः सन्ति तेषु सर्वेष्वपि घटावयवेषु अस्य स्थितिः नास्ति। कथं तर्हि? कतिपय अवयवव्याप्त्या एव। एतत् संयोगिनी इत्युक्ते चैत्रकटयोः यः संयोगः वर्तते, संयोगिनि आधारे घटे सकलावयवव्याप्तिः नास्ति चैत्रेण। कथं तर्हि? कतिपय इत्युक्ते किञ्चिदवयव्याप्तिः वर्तते इति वर्तते। इदं भवति औपश्लेषकः आधारः इति। वैषयिकं नाम विषयः इत्युक्ते अनन्यभावे विषयशब्दः इति नागेशोपाध्यायः जातेरस्त्री विषयादयोपधाद्यसूत्रव्याख्यायां शेखरे वदति। कथम् इत्युक्ते तत्र विषयशब्दः अस्ति सूत्रे, अनन्यभावः अर्थः विषयशब्दस्य तत् कृतं नाम विषयः इत्युक्ते अनन्यभावः तेन कृतं वैषयिकं। यथा खे शकुनयः गुरौ वसति इत्यत्र अत्र संयोगसम्बन्धः अपि नास्ति, समवायसम्बन्धोऽपि नास्ति इति हेतोः वैषयिकः सम्बन्धः इत्युच्यते। यथा खे शकुनयः नाम शकुनीनाम् आधारभूतं यत् खम् आकाशं तत्र वैषयिकाधारः इति। एवं गुरौ वसति शिष्यः, शिष्यः गुरूणां सन्निधौ वसति इत्युक्ते अत्र गुरुः वैषयिकाधारः भवति। एवं अभिव्यापकम्, अभि इत्युक्ते सर्वात्मना व्यापकम्, अभिव्यापकम्। यथा तिलेषु तैलं दध्निसर्पिः नाम यावन्तः तिलाः तत्र सन्ति निखिलेष्वपि तिलेषु सर्वावयवेष्वपि तैलं वर्तते। दध्निसर्पिः इत्युक्ते दध्नः यावन्तः अवयवाः सर्वेषु तेषु अवयवेषु सर्पिः वर्तते हेतोः अत्र तिलेषु तैलमित्यत्र तिलाः अभिव्यापकाधिकरणसंज्ञकाः भवन्ति। दध्निसर्पिः इत्यत्र दधि अभिव्यापकम् अधिकरणं भवति। एवं स्थिते आधारस्य आधेयेन सम्बन्धः त्रिष्वपि अनुगतः इति पूर्वमुक्तम्। सम्बन्धस्य भेदात् त्रित्वेन व्यवहारः। सम्बन्धः त्रिष्वपि वर्तते। यथा कटे आस्ते संयोगिनि आधारे कटे किञ्चिदवयव्याप्त्या चैत्रसम्बन्धः अस्ति इति हेतुः औपश्लेषिकाधारः। तिलेषु तैलं समवायिनि तिलादौ तैलादेः सकलावयव्याप्त्या सम्बन्धः अस्ति इति हेतोः अभिव्यापकम् अधिकरणम्। खेशगुणयः इत्यत्र आकाशस्य अखण्डत्वात् तात्विकावयवाभावः इति हेतोः तत्र वैषयिकम् अधिकरणम्। यद्यपि घटाकाशः मठाकाशः पटाकव्यवहारः वर्तते तत्र कल्पितदेशत्वं तद्वत् खेशकुनयः गुरु वसति इत्यत्रापि कल्पितदेशत्वात् वैषयिकम् अधिकरणं भवति। एवं स्थिते एतावत्पर्यन्तं कटे शेते स्थाल्यां तण्डुलं पचति इत्यादि मोक्ष इच्छा अस्ति उदाहरणानि प्रसिद्धानि। अन्यान्यपि कानिचन उदाहरणानि स्वीकृतानि। यथा गुरौ वसति इत्यत्र शिष्यस्य गुरुवधीनायां वृत्तौ वैषयिकाधिकरणं गुरुः। उपश्लेषः अत्र बौद्धः। युद्धे सन्नह्यति इत्यत्र युद्धोद्देशेन कवचादि संवहन प्रवृत्तेः युद्धं विषयः। कुत्र? युद्धे सन्नह्यति। इदानीम् आद्यम् उदाहरणं गुरौ वसति, द्वितीयं युद्धे वसति। गङ्गायां घोष इत्यत्र गङ्गा शब्दः सामीप्याद्देशवृत्तिः इति औपश्लेषकमेव तत्। अत्र गङ्गायां सामीप्याद्देशवृत्त्यधिकरणत्वारोपः बोध्यः। एवं शत्रोरभावे सुखम् इत्यादौ बौद्धमेव तत् अधिकरणम् इति। अत्र गुरौ वसति, युद्धे सन्नह्यति, गङ्गायां घोषः, शत्रोरभावे सुखम् इत्यत्र अधिकरणसंज्ञायाः प्रस्तावना कृता। गुरौ वसति नाम गुरुवधीनः सन् शिष्यः तम् आधारीकृत्य वसति इति हेतोः वैषयिकाधारः गुरुः। युद्धे सन्निह्यति इत्यत्र युद्धम् उद्दिश्य कवचादिधारणे प्रवर्तते। अतः युद्धं विषयः।
अतः वैषयिकम् अधिकरणम्। गंगायां घोषः आधारस्य तीरस्य किंचिदवयव्याप्त्या औपश्लेषकम् अधिकरणम्। शत्रोरभावे सुखम्, अत्र अभावः इत्युक्ते अविद्यमानत्वम्। अविद्यमानः पदार्थः कथम् अधिकरणं भवति? अधिकरणं नाम आधारस्य अधिकरणसंज्ञा विधीयते। शत्रोरभावे नाम अभावस्य अधिकरणसंज्ञा। अभावो नाम अविद्यमानः इत्यर्थः। अविद्यमानस्य कथम् अधिकरणत्वम्? अधिकरणं क्रियाजनकम्। अभावस्य कथं क्रियाजनकत्वम् इति प्रष्टुः आशयः। तत्र समाधानोक्तं बुद्धिपरिकल्पितम् अधिकरणं नाम बौद्धम् अधिकरणं। यथा चोरात् बिभेति इत्यादिषु बौद्धम् अपादानम् अस्माभिः उक्तं, तद्रीत्या अत्रापि बौद्धम् अधिकरणं भवति। एवं स्थिते भर्तृहरेः या द्वितीया कारिका वर्तते तदर्थस्य विवरणं नागेशोपाध्यायेन कृतं। यथा उपकारान् आह अविनाशे इत्यादि। अविनाशः तिलकृतः उपकारः तैलस्य। तिलनाशे हि तैलं विकीर्णं नश्येत्। पर्यङ्के शेते इत्यादौ शैतृगुरुत्वस्य प्रतिबन्धे पर्यङ्कस्य स्वतन्त्रता उपकारः। खे शकुनयः इत्यादौ दिग्विशेष संबन्धात् स्वीय परिवर्तनम् उपकारः। गुरुणा शिष्यस्य संस्कारः इत्येवमादयः ऊह्याः इति हेलाराजः। इदानीं द्वितीयस्यां कारिकायां श्रीमता भर्तृहरिणा अधिकरणस्य उपकारकाः इत्युक्तं। यथा तिलनाशे हि तैलम्, अतः तिलेषु तैलम् इत्यत्र अधिकरणं वर्तते, उपकारः किञ्चिदस्ति। पर्यङ्के शेते इत्यत्र अधिकरणं, तत्र उपकारः अस्ति। कः उपकारः इत्युक्ते शयितायः चैत्रः तस्य यद् गुरुत्वं, तस्य यः भारः, तं भारं प्रतिबध्नाति अयं पर्यङ्कः इति हेतोः स्वतन्त्रता अत्र उपकारः। एवं केशकुनयः इत्यत्र दिग्विशेष संबन्धात् स्वीय परिवर्तनम् उपकारः। गुरुणा शिष्यस्य संस्कारः तत्र भवति इति हेतोः स एव उपकारः इत्येवरीत्या सर्वस्मिन्नप्यधिकरणे स्वीयः स्वीयः कश्चन उपकारः भवत्येव इति हेलाराजेन उक्तम् इति। उपकारः नाम रक्षणम्। तिलाः स्वयम् अविनश्यन्तः तैलस्य आधाराः भवन्ति। तिलनाशे तैलं विकीर्णं विनश्येत्, अतः तिलाः तैलस्य उपकाराः भवन्ति। नाम विनाश निवारण द्वारा। एवं पर्यङ्के शेते पूर्वमुक्तं शयितुः चैत्रादेः गुरुत्वं निरुणद्धि अयं पर्यङ्कः, अतः अत्र गुरुत्वस्य निरोधः उपकारः भवति। खे शकुनयः शकुनीनां दिग्विशेष संबंधे स्वीयम् अनुकूल परिवर्तनम् उपकारः इति। गुरौ वसति शिष्य संस्करणम् अत्र उपकारः। अत्र उपकारः कः इत्युक्ते जाग्रते श्रूयताम्। पर्यङ्के शेते इति उदाहरणे यथा चैत्रादिः कर्ता अधस्ताद् न पतेत् इत्येवं रक्षति पर्यङ्कः तं, नाम तस्य गुरुत्वस्य प्रतिबंधक अधः पतनं यथा न स्यात्, तद्रीत्या गुरौ वसति इत्युक्ते गुरुकुले गुरूणां सन्निधौ गुरूणां पादसन्निधौ वसनेन स्थित्य शिष्यस्य कश्चन संस्कारः आयाति, सः संस्कारः एव अत्र उपकारशब्देन व्यवह्रियते। एवं प्राच्यामुदेति उदीच्यामस्तमिति सर्वत्रापि एवमेव। कर्तृकर्मद्वारा क्रियाश्रयत्वं त्रिष्वपि अधिकरणेषु तुल्यम्। अनया रीत्या अस्मिन् पाठे तण्डुलं पचति इत्यादौ तण्डुलादेः अधिकरणत्व शङ्का, तस्याः शङ्कायाः वारणं, मोक्षे इच्छति इति प्रयोगः स्यादिति आपत्तिः तद्वारणं, वाक्यपदीयोक्तरीत्या उदाहरण प्रदर्शनम्, एवमेव उपकाराणां भेदः। त्रिष्वपि अधिकरणेषु औपश्लेषके वा वैषयिके वा अभिव्यापके वा सम्बन्धः त्रिष्वपि अनुगतः तुल्यः वर्तते, किन्तु तत्तत् प्रदेशभेदेन सः सम्बन्धः भिन्नः भिन्नः भवति। गुरौ वसति इत्यादिषु तत्तत् अधिकरणता निरूपणम् एवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।